अथ शुक्राकवचां श्रीपार्वत्युवाच महादेवा विरूपाक्षा सर्वतन्त्रप्रकाशकृत् कथयस्व महादेवा कवचां भार्गवस्य च। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि शुक्रस्य कवचं मुदा अस्या प्रपठनाद्देवी पुत्रा पौत्रान्वितो भवेत्। कवचस्य प्रसादेन वन्द्या च पुत्रिणी भवेत्। अथ विनियोगः अस्य श्रीशुक्रकवचस्य भार्गव ऋषिः पंक्तिश्छन्दः श्रीशुक्रो देवता सर्वाभीष्टसिद्ध्यर्थं जपे विनियोगः। अथ ध्यानम् ॐ शुक्रां भोजकटां विप्रां भार्गवं च नवाङ्गुलां पद्मस्तमावयेत् सूर्यमुखां श्वेतां चतुर्भुजां सदाक्षाबरकरकादण्डहस्तां शीताम्बरां सक्राधिदैवतां ध्यायेत् शची प्रत्यधिदैवताम्। ॐ ह्रीं श्रीं शुक्राय नमः इति ध्यानम्। अथ कवचम् ह्रां बीजं मे उरः पातु ह्रीं शिरः पातु मे सदा। ह्रां बीजं मे शिखां पातु ह्रीं बीजां कवचं मम। ह्रौं नेत्रे मे सदा पातु ह्रां सर्वाङ्गां सुलोचने। अकारादि स्खकारान्तां वर्णां पञ्चाशदेवतु ऊर्ध्वमधः चतुर्दिक्षु सर्वत्र पातु भार्गवः। इदं हि कवचं दिव्यां भृगुरिष्टविनाशनं शतधा पठनाद्देवी पुराश्चर्यफलं लभेत्। सूर्ये तोलिगते देवी भृगुवारे निशामुखे शतधा पठनाद्देवी शुक्रावृद्धिः प्रजायते। ध्वजभङ्गादिरोगाश्च क्षिप्रां नश्यन्ति पार्वती। इदं कवचमज्ञात्वा भृगुमन्त्रं जपेत्तु यः निष्फला जपपूजा च मृते च नरकं व्रजेत्। इति श्रीसाधुसंकलिनी तन्त्रे हरपार्वती संवादे श्रीशुक्रकवचं सम्पूर्णम्। ॐ